देवी शिवायै सर्वं नमः नमः प्रकृतिवज्रायै धीरात्मदास्मदा गौरायै नमो नित्यायै गौरे रात्रे नमो नमः ज्योत्स्नायै नेत्ररूपिण्ये सुधायै सर्वं नमः कल्याणी प्रणदावृत्ते सिद्धे गोर्णे नमो नमः नैरत्ये गोवृगां विष्णे सर्वार्थे नमो नमः रुद्राये रुद्रवाराये साराये सर्वकारिणे कार्तिकदैव कृष्णाये धूम्राये सततं नमः अग्राये तदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाये देवे नृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शक्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्याधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नित्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चिदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु ज्ञानिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सद्गारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः विद्यानामुष्टा श्रीभूतानामखिलेशया भूतेषु सततं तस्यै व्याप्ते देवे नमो नमः श्रीरूपेण या कृतस्वामिका संस्थिता जगत् नमस्तस्यै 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 नमो नमः सुधासुदेव पूर्वाभीष्टसंप्रया तदा सुदेन्द्रेण दिव्येषु सेविता तयोदसाया शुभहेतुनीश्वरी शुभानि भद्राणि हन्तु यावदः या साम्प्रतं चोपदैत्यदाभिधे अस्माभिशाय सुधेर्नमस्यते या यस्मिता दक्षिणमेव हन्तिना सर्वोपदो वक्तव्यं नमोऽर्थिः गन्धेवीं सर्वं गन्धेवीं सर्वं योगेश्वरी योगेश्वरी सर्वस्तावरणस्य भद्रेण
योगवन्दरि समस्तावरणीं सुभद्रयं ममोधमाष्टवस्तु एवमेव त्वया कार्यम् अस्मद्वैरिणाशनं योगानिशेषान्